नाम उपब्रह्माचरणवच्छस्य मानञ्च दुशृङ्गोमी गौर एतदो तद्वानुशृङ्गात्रयोस्य पादाग्निशीर्षे सप्तस्तास्वस्य हृदा बद्धो वृषभोरो रवितिमो देवो मर्त्या आविवेश मूर्धानन्दिवो औरदिं पृथिव्या वैश्वानरमृता जातमग्निं कविं सम्राजवती दिञ्जनानामासन्नापात्रञ्जरेन्द्रदेवाः ॐ पुनस्वादित्या रुद्रावसवसमिन्द्रधामुदर्ब्रह्माणो वसुरेत यज्ञैः कृतेन त्वं तन्वो वरदेषु सत्या सन्तु यजमानस्य कामाः ॐ पूर्णाचर्विपरापद सुपूर्णा पुनरापद वज्रेव विक्रीणावः इषमूर्जौ शतकृतो ॐ सप्तते अग्ने समितः सप्तयुवा सप्तरुषाय सप्तनाम प्रियाणि सप्तहोत्रा सप्तदात्वा इति सप्तयो नीरावृणस्वा घृतेन ॐ धामन्ते विश्वभुवनवति श्रुतमन्तः समुद्रे हृत्यान्तरायुषे अपामनेके समिते आवृतः समश्याम मधुमन्तन्त ऊर्ण्यौ स्वाहा। ॐ पूर्णाहुतिमुत्तमाञ्जहोते सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठते पूर्णाहुतिमुत्तमाञ्जहोते प्रत्युत्तप्ते स यद्वाय नमः पार्वतीपते हर हर महादेव जय जगदम्बौदयोस्तु सिद्धान्तवधूतचन्द्र श्री गुरुदेव दत्त। माऊली माता।